परमजी शक्तितः 2024 मार्च मासः सफलः अभवत्। अत एव मासिक परम निवेदनः पप्रवा 1तः 8 पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणम शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। पप्रवा 9 परम जी अस्मिन् परम निवेदने स्वस्यं दिव्यं शक्तिं ददातु। मार्च मासे मम कृते P3Y कृते च लाभप्रदं कृत्वा। अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत् कुरु। धनस्य सम्यक् उपयोगः करणीयः। P3Y प्रचारः अहम् अपि व्ययं करिष्यामि। धनेन प्रगति कृत्वा तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सम्मुखे सर्वेषां P3Y कार्यकर्तॄणां सन्मुखे च सर्वदा विनयशीलः भविष्यामि तथा च P3Y कृते समयं गृह्णामि। चार्टर्ड अकाउण्टेण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धि P3Y कक्षायां भागं गृह्णात्। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। मार्च मासे यत् पत्र करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु। यशः ददातु। अहम् अतीव उत्तमं P3Y अभियानकः भवितुम् इच्छामि। अस्माभिः परमजीस्य प्राणिनः अन्वेष्टव्या। मिशन समृद्धि P3Y शक्ति अंतर्गत मम क्षेत्रस्य अन्तः सप्ताहे 1तः 8 घण्टापर्यन्त जनानां कृते गुड्लक् पप्रकार्ड् GLPC प्रदास्यामि। अहं प्रति बुधवासरे मासस्य अन्तिमदिने च मम प्रचारकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वक्ष्यामि। P3Y शक्त्या अधिकं सस्यं भविष्यति। पशूनां दुग्धस्य वृद्धिः भविष्यति। गुणवत्ता वर्धते। महत् लाभः भविष्यति। साहसं ददातु। अपरिचितेभ्यः P3Y इत्यस्य प्रचारार्थ साहसं ददातु। P3Y इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः P3Y कर्ता अस्मि। अन्येषाम् अपि करिष्यामि। मार्च मासे अस्मिन् वसन्त ऋतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधक शक्तिः च वर्धते। शीतः, कोरोना, मलेरिया, डेङ्ग्यू इत्यादयः रोगाः न भवेयुः। यदि आहतः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। अहं मासस्य अन्तिमे रविवासरे रोगनिवारण P3Y कक्षायां भागं गृह्णात्। मनः च मम कृते P3Y कृते सुखी कुरु। अहं नित्यं परम योगं करिष्यामि। प्रतिदिनं 3 वारं परम योगं च 3 वारं वा अधिकवारं विशेष परम योगं च करिष्यामि। सद्बुद्धिः वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् निष्कासयन्तु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय P3Y सार्वजनिककार्यमपि कर्तव्यं। शुक्रवासरे परमजी ध्यान कक्षायां भागं गृह्णामि। मार्च मासे P3Y इत्यस्य तार्किक प्रचारार्थ विशेष बुद्धिं शक्तिं च ददातु। अहं जनान् वक्ष्यामि। तेषाम् ईश्वरं धर्म प्रति विश्वासं कुर्वन् भवः
परन्तु पितृवाय इत्यस्य शक्तीनां यत्किमपि लम्बितं कार्य सम्पन्नं भविष्यति, व्याधितः मुक्तिं प्राप्स्यति, आयस्य वृद्धिः च भविष्यति। दैनिक ऑनलाइन पितृवाय कक्षा P3YTHF अथवा अन्य शाखा चेनलेषु प्रसारितं भविष्यति। राष्ट्रव्यापी अहं सम्पूर्णविश्वे विपत्तिग्रस्तानां जनानां कृते गुड्लक् पप्रकार्ड् अर्पयिष्यामि, तेभ्यः परं योगं च पाठयिष्यामि। अहं जनान् पितृवाय इत्यस्य त्रीणि महान् सूत्राणि वदन् एव भविष्यति। 1. सत्यं पितृवाय कार्याणि सम्पादयति, न तादृशी विधिः लोके यस्मिन् पितृवाय शक्तिः कार्य न करोति। 2. पात्रता प्रामाणिकता आज्ञापालन वीरता। हसनभव मां हसनभवः पितृवाय कक्षासु उपस्थिताः भवन्तु, उमरगामं गच्छन्तु। 3. जयघोष उपदेशं विना मोक्षः नास्ति। मम कुले शान्ति सुखं च भवतु, मया अनावश्यकं क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति उत्तमाः भवन्ति, तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं सङ्गतिप्रदात्वम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु, परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धिं ददातु, बालकान् सम्यक् मूल्यानि ददातु। सत्यं शिक्षयतु, पितृवाय शिक्षयतु। अहं प्रतिदिनं कुशलं छात्रं परं निवेदनं पाठयिष्यामि, परं विद्यामन्त्रं दीक्षा च प्रदास्यामि। गृहे धनवृद्धि हेतु परं लक्ष्मीमन्त्र दीक्षा अपि गृह्णामि। पितृवाय गर्भगीता पठिष्यति, पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोषहरे पनोति, ग्रहाणां दुष्प्रभावः, शत्रुस्य दुष्टदृष्टिः, हानिकारकसङ्गतिः, प्रेतात्मा, आर्थिकसमस्याः, दुर्घटना, अग्निः, भूकम्पः, आन्धी, तूफान, प्राकृतिक आपदाः, नकारात्मक विचाराः इत्यादिभ्यः बाधाभ्यः मम परिवारस्य रक्षणं कुर्वन्तु। इदम् उमरगाम PDME यात्राकक्षायां भागं गृहीत्वा पितृदोषोत् मुक्तिं प्राप्तुं सहायकं भवति। गम्भीरस्थितिः न उपद्यते। यदि आगच्छति तर्हि अहं पितृवाय शक्तिना सह पारं करिष्यामि। उमरगामे परमजीनां PDME शक्ति, कुंभशक्ति, इच्छापूर्तिशक्ति स्थापितः अस्ति। उमरगाम पितृवाय केन्द्र गत्वा इच्छा शीघ्रं पूर्णा भवति। उमरगाम PDME अधिक पितृवाय शक्ति इच्छुक कट्टर पितृवाय कर्ता परमजी इत्यस्य आदेशानुसार निरन्तरं यात्रां करिष्यति। उमरगाम PDME यात्राकक्षा मार्च 10 रविवासरः प्रातः 9 वादने समुद्रतट पितृशान्ति परमयोग, प्रातः 10 वादने PDME केन्द्रकक्षा। उमरगाम पितृवाय केन्द्र आगन्तु मोबाइल +91 88 499 69887 सूचयिष्यति। अहं पितृवाय पञ्चाङ्गे लिखितान् सर्वान् उत्सववर्ग प्रेमेण आचरिष्यामि। वडोद पितृवाय ब्रांच सेंटर स्थापना दिन मासिक विद्यार्थी कक्षा मार्च 4 सायं 4 वादनं, महाशिवरात्रि मार्च 8, गोलीगर मेला प्रचार मार्च 17, होली उत्सव मार्च 24, धुलेंडी उत्सव मार्च 25। महाशिवरात्रि उत्सवस्य कृते अहं यथाशक्ति उमरगामं गत्वा सायं 7 वादनस्य कक्षायां भागं गमिष्यामि। डॉक्टर अजितः यूट्यूबे 2-3 मिनिट् यावत् वीडियो मध्ये जनानां प्रश्नानाम् उत्तरं दत्तवान् अस्ति।
अहं तत् पश्यामि। फरवरी मासे नगीनभाई पटेल सचिननगरे तथा भाविन कंसारा मैधरपुरायां स्वस्यं पृथ्वीवाई शाखा केन्द्र स्थापना दिवसः महत्ता धूमधामेनः आचरति। अहम् अपि प्रेरणाम् आदाय स्वक्षेत्रे पृथ्वीवाई शाखा केन्द्रम् आरभ्येयम्। मार्च मासस्य प्रारब्ध परमजी भवद्भ्यः अर्पणम्। मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् अस्य मासिकस्य परम निवेदनस्य बहुधा प्रचारं करिष्यामि। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। पृथ्वीवाई कर्मचारिणां सेवायां करिष्यामि। तेषां सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। पृथ्वीवाई केन्द्रं स्वच्छं च स्थापयिष्यामि। अहं परमजीस्य आदेशम् अनुसृत्य करिष्यामि। वर्तमान समये अपेक्षया अधिकं सुखी, समृद्धं, शान्तं, स्वस्थं, रोगमुक्तं, आनन्दितं, पराक्रमी, वीरं, विनयशीलं च मां कुरु। मम मार्च मासस्य पृथ्वीवाई शक्तिशः श्रेष्ठं भवतु। आवश्यकतानुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजित मोबाइल +91 81 60 711 859 संपर्कं करिष्यति। पप्रवादसम् इच्छापूर्णता एव अहं परमजी प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि। अथवा परमजी 1 लीटर् जलं वा 1 पुष्पं वा अर्पयिष्यामि। पप्रवा 11 इच्छापूर्णा भवति तदा अहं नूतनव्यक्तिं प्रति गुड्लक् पप्रकार्ड् अर्पयिष्यामि। एकम् ऑनलाइन पृथ्वीवाई कक्षायां भागं गृह्यात्। पृथ्वीवाई वेबसाइट p3ythf.com इति स्थानं गमिष्यति। मम चमत्कारिकं पृथ्वीवाई अनुभवं वाट्सएप द्वारा 1-2 मिनिट् यावत् प्रेषयिष्यति। अहं पृथ्वीवाई परमज्ञान पत्रिका द्वितीयवर्षस्य 2 अंकः पृथ्वीवाई शक्ति से आवक वृद्धि कर्ज मुक्ति हिंदी गुजराती मम गृहे तस्य आदेशं करिष्यति। अहम् अस्याः पत्रिकायाः वार्षिकसदस्यतां 2 वर्षः गृह्याम्। इति मासिक परम निवेदनं तस्य फलं च परमजी भवतः समर्पितः।